हरि ओम श्री गुरुभ्यो नमः। भगवद्गीता चतुर्थोऽध्यायः श्लोक 31। यज्ञशिष्टामृतभुजः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् यान्ति ब्रह्म सनातनम् नायं लोकोऽस्त्य यज्ञस्य नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम कुतोऽन्यः कुरु सत्तम यज्ञशिष्ट ष्टामृतभुजः यान्ति ब्रह्म सनातनम् यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमः।